महागणाधिपतये नमः नानाविध परिमलपुष्पाञ्जलान् समर्पयामि अतः देवतेन ये ग्रह अरिष्ट दुष्ट स्थानेषु स्थितां तेषां ग्रहाणां अत्यंत अनुकूलता शुभ एकादश फल व्याप्त्यर्थं श्री ब्रह्मसहित सत्यनारायण स्वामी प्रवर्तकता समेन यदान शक्तेन आदित्यादि नवग्रह देवता पूजां च करिष्ये आदित्याय च सोमाय मंगलाय शनिभ्यश्च राहवे केतवे नमः। तदनन्तरे नवग्रह देवता पूजां च करिष्ये प्रथमे सूर्यग्रहाराधने नियोगः सूर्यग्रहदेवतास्तु सम्प्राप्य सूर्यपूजां च कारयेत् सूर्यध्यानं प्रवक्ष्यामि सूर्यग्रहदेवतामावाहयामि स्थापयामि पूजयामि नमस्करोमि। तदनन्तरे चन्द्रग्रहदेवता पूजां च करिष्ये चंद्रग्रहदेवता पूजां च करिष्ये ओम आप्यायुष्वासनामदेवं भवावे चंद्रग्रहो देवतास्तु सम्प्राप्य चंद्रपूजां च कारयेत् चंद्रध्यानं प्रवक्ष्यामि नेत्र ज्ञान पीडोप उपशान्ते मंडपस्थाने आग्नेयभागे दक्षिणाकारमण्डले अधरे सम्प्राप्ते कुजपूजां च कारयेत् कुजध्यानं प्रवक्ष्यामि रोग पीडोप उपशान्ते अदा मंडपस्थाने दक्षिणभागे देवता कारयेत् कुजध्यानं प्रवक्ष्यामि बुद्धि पीडोप देवता प्रतिदेवता बुधग्रह देवता गुरु पूजां च कारयेत् कुजध्यानं प्रवक्ष्यामि पीडोप शान्ति అమ్మా మీరు కొద్దిగా ఏమనుకోవద్దు మీరందరూ ओम गंगे यमुने जवा कृष्णा गोदावरी सरस्वती नर्मदे सिंधु पूजा कलशोदकेन पूजा द्रव्यानि संप्रोक्ष देवानां प्रोक्षः आत्मानां पुंडरीकाक्षं समाभ्यन्तरशुचिः पुंडरीकाक्षाय नमो नमः। श्रीमन्महागणाधिपतये नमः नमस्कारान् च करिष्ये। तदनन्तरे प्रथमे श्री बाजा ब्रह्मादेवी श्रीमन्महागणपतिदेवतामावाहयामि स्थापयामि पूजयामि गणाधिपतये नमः। अतः शुद्धोदकपूर्वकस्नानम् ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षिरे ఎక్కువసేపు అయితే అందరూ ఫుల్ అవుతుంది అప్పుడు ఇక రామ్గానే ఇక రామ్గానే అంటారు दक्षिणासहिताम्बूलं समर्पयामि हिरण्यगर्भगर्भस्थं एकमेदं विवाहो अनन्तपुण्यमनः शान्तिश्रेयश्चमे दक्षिणासहिताम्बूलानि समर्पयामि अथ मङ्गलकर्पूरनीराञ्जनदीपम्
नमस्ते